ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ श्रीमात्रे नमः। आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमदो बलमिन्द्रियाणि च सर्वाणि। सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोद निराकरणवस्त्वनिराकरणं मेस्तु। तदा आत्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्तिः शान्तिः शान्तिः। ॐ केनेषितं पतति प्रेषितं मनः केन प्राणप्रदमप्रैतियुक्तः। केनेषितां वाचमिमां वदन्ति चक्षुश्रोत्रं कवुदेवो युनक्ति। श्रोत्रस्य श्रोत्रं मनसो मनो यद्वाचो हवासं सवु प्राणस्य प्राणः। चक्षुषश्चक्षुरतिमुच्यधीरा प्रेत्या आस्माल्लोकादमृता भवन्ति। न तत्र चक्षुर्गच्छति न वाग्गच्छति नो मनो न विद्मो न विजानीमो यदैतदनुशिष्यादन्यदेव तद्विदिताददो अविदितादधि इति सुश्रमपूर्वे एषाय्येनस्तद्व्याचचक्षिरे यद्वा आचानभ्युदितं येन वागभ्युध्यते तदेव ब्रह्मत्वं विद्धि नेदयदिदमुपासते। यन्मनसा न मनुते येनाहुर्मनोमतं तदेव ब्रह्मत्वं विद्धि नेदयदिदमुपासते। यच्चक्षुषा न पश्यति येन चक्षुगुंसि पश्यति तदेव ब्रह्मत्वं विद्धि नेदयदिदमुपासते। यच्छ्रोत्रेण न शृणोति येन श्रोत्रमृदगुं श्रुतं तदेव ब्रह्मत्वं विद्धि नेदयदिदमुपासते। यत्प्राणेन न प्राणिति येन प्राणः प्रणीयते तदेव ब्रह्मत्वं विद्धि नेदयदिदमुपासते। यदि मन्यसे सुवेदेति तब्रह्मेवापि नूनत्वं वेत्तब्रह्मणो रूपं। यदस्यत्वं यदस्य देवेष्वदनुमीमांस्यमेव ते मन्ये विदितं। नाहं मन्ये सुवेदेति नो न वेदेति वेद च। यो नस्तद्वेद तद्वेद नो न वेदेति वेद च। यस्यामतं तस्य मतय्यस्य न वेदसः। अविज्ञातं विजानतां विज्ञातमविजानतां। प्रतिबोधविदितं मतममृतत्वं हि विन्दते। आत्मना विन्दते वीर्यं विद्यया विन्दते मृतम्। इह चेदवेदीदधि सत्यमस्ति न चेदिहा वेदीन्महती विनष्टिः। भूतेषु भूतेषु विचित्य धीरा प्रेत्या आस्माल्लोकादमृता भवन्ति। ब्रह्म देवेभ्यो विजिज्ञे तस्य ब्रह्मणो विजये देवा अमहीयन्त। त ऐक्षन्तास्माकमे वायं विजयोऽस्माकमे वायं महिमेति। तद्दैषां विजज्ञौ तेभ्योः प्रादुर्बभूव तन्न व्यजानत किमिदयक्षमिति। तेऽग्निमब्रुवन् जातवेद एतद्विजानीहि किमेतद्यक्षमिति तदेति। तदभ्यद्रवत्तमभ्यवदत्कोऽसि इत्यग्निर्वा अहमस्मीत्यब्रवीज्जातवेदा वा अहमस्मीति। तस्मिन् त्वयि किं वीर्यमित्यपेतगुं सर्वं दहेयं यदिदं पृथिव्यामिति। तस्मै तृणन्यददा वेदद्दहेति।
तदुपप्रेयाय सर्वजवेन तन्न सशाका दुग्धं सतत एव निववृतेनैतदशकं विज्ञातुं यदेतद्यक्षमिति अदवायुमब्रुवन् वायवेतद्विजानीहि किमेतद्यक्षमिति तदेति तदभ्यद्रवत्तमभ्यवदत्कोऽसीति वायुर्वा अहमस्मीत्यब्रवीन्मातरिस्वाव अहमस्मीति तस्मिन् त्वयि किं वीर्यमित्यपेतगुं सर्वमादधीय यदिदं पृथिव्यामिति तस्मै तृणन्निददावेतदादस्वेति तदुपप्रेयाय सर्वजवेन तन्न सशाका दातुं सतत एव निववृतेनैतदशकं विज्ञातुं यदेतद्यक्षमिति अदेन्द्रमब्रुवन्मघवन्नेतद्विजानीहि किमेतद्यक्षमिति तदेति तदभ्यद्रवत्तस्मात्तिरोददे स तस्मिन्नेवाकाशे स्त्रियमाजगाम बहुशोभमानामुमागुं हैवमतीं स्तागुं होवाच किमेतद्यक्षमिति सा ब्रह्मेत्युहोवाच ब्रह्मणो वा एतद्विजये महीयद्वमिति तदो हैव विदाञ्चकार ब्रह्मेति तस्माद्वा एते देवा अतितरामिवान्यान् देवान्यदग्निर्वायुरिन्दस्तेन ह्येनन्नेदुष्टं पस्पृशुस्ते ह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्माद्वा इन्द्रोऽतितरामिवान्यान् देवान् सह्येनन्नेदिष्टं पस्पर्शसह्येन प्रथमो विदाञ्चकार ब्रह्मेति तस्यैष आदेशो यदेतद्विद्युतो व्यदुद्वता इतिर्म्यमीमिषद इत्यदिदैवतम् अधाध्यात्मं यदेतद्गच्छतेव च मनोन्नेन चैतदुपस्मरत्यवीक्ष्णगुं सङ्कल्पः तद्दतद्वनन्नाम तद्वनमित्युपासितव्यं स ययेतदेवं वेदाभिहैनगुं सर्वाणि भूतानि संवाच्छन्ति उपनिषदम्बो ब्रूह्यीतुक्तात उपनिषद्ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोदमकर्मेति प्रतिष्ठा वेदा सर्वाङ्गानि सत्यमायतनम् यो वा एतामेवं वेदापहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति ॐ आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमदो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोद निराकरणमस्त्वनिराकरणं मेस्तु तदा आत्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्तिः शान्तिः शान्तिः।